उद्बोधनार्थं निवेद्यन्ते। प्रोफेसर सुदेश कुमार शर्मा महोदयाः निदेशकाः केन्द्रीय संस्कृत विश्वविद्यालय जयपुर परिसरस्य स्वकीयेन उद्बोधनेन सभां कृतार्थयन्तु मान्याः गुरवः। ओम नमः सर्वाभ्यः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। संस्कृत सप्ताहाचरणम् आश्रित्य आयोजितायाम् अस्यां सभायां मंचस्थाः येषां सान्निध्ये वस्तुतः अयं सारस्वतयज्ञः सम्पादितः भवति तादृशः महामण्डलेश्वरः स्वामी पादाः ज्ञानेश्वरपुरी वर्याः, अस्य कार्यक्रमस्य मान्याः अध्यक्षाः, संस्कृतभारत्याः अपि अध्यक्षाः मान्याः हरिशंकर भारद्वाज वर्याः, सुहृदः कार्यक्रमस्य च विषयप्रवर्तकाः आचार्याः वायस् रमेश्वर्याः, कार्यक्रमस्य कुशलाः संचालकाः अस्माकं शिष्याः डॉक्टर शिवचरणवर्याः, प्रास्ताविकम् उक्तवन्तः डॉक्टर रघुवीर प्रसाद शर्माणः, मम समक्षम उपस्थिताः बहवः सुपरिचिताः संस्कृतस्य अनुरागिणः सेवाव्रतिनः अत्र समागत्य महान्तं हर्षम् अनुभवामि। यतोहि संस्कृत कार्यं केवलं शैक्षिकम् अथवा शिक्षा संस्थायाः एव कार्यं न इति, अयमपि कश्चन परिवेशः परिवर्तमानः वर्तते, अवलोक्यते। नो चेत् वराकायं भाषा केवलं छात्रेषु अध्यापकेषु एव समाश्रिता आसीत्, समाजस्य भूमिकैव न लक्ष्यते स्म। अस्माभिः तु प्रायेण 40 वर्षाणि तु सेवाकार्ये एव अतीतानि वर्तन्ते, तथा पूर्वम् अस्माकं छात्रत्वमपि आसीत्, अतः बहवः परिवेशाः अवलोकिताः। परन्तु संस्कृतस्य यादृशः आभिमानिकः परिवेशः अधुना अस्ति, सः परिवेशः 40 वर्षेभ्यः पूर्वं नासीत्। तेन किम्? अन्तरं तु तेनैव भवति। यतोहि अस्माकं सर्वमपि कार्यं संस्कृतस्य यद् वर्तते वैयक्तिकं तु किमपि नास्ति। समाजस्य कृते वर्तते, राष्ट्रस्य च कृते वर्तते। परन्तु राष्ट्रस्य यादृशी दृष्टिः अस्माकं कार्यं प्रति और कार्यकर्तारं प्रति यादृशी दृष्टिः स्यात्, यादृशः दृष्टिकोणः स्यात्, तस्य अन्तरं पतत्येव। भवन्तः कार्यं कर्तुम् उत्साहं स्वीकुर्वन्ति वा, अथवा भवन्तः किं कार्यं कुर्वन्ति, समाजे लाभः कः, काचन एतादृशी भाषा या अन्यैः न पठ्यते, तत्र भवन्तः जीवनं यापयन्तः वर्तन्ते, अस्तु न। गृहे वृद्धाः भवन्ति, पालनीयाः भरणीयाः भवन्ति एव खलु, तत् नास्ति। अधुना महदन्तरम् अस्माभिः अधुना अवलोक्यते। वयमेव पूर्वं संस्कृतम् अस्ति इति वदन्तः आसन्। ये पश्यन्तु, संस्कृतं काचन भाषा, संस्कृते इदम् अस्ति, संस्कृते। परन्तु अयं परिवेशः कीदृशः, जनाः आगत्य पृच्छन्ति संस्कृते एतदस्ति एतदस्ति एतदस्ति, परन्तु वयं न जानीमः। बोधयतु कियत् अन्तरं वर्तते, तर्हि वक्तुं मनः भवति। वक्तुं मनः भवति चेत् तर्हि पठितुं मनः भवति। यदि पठितं नास्ति तर्हि किं वदामः।
तादृशी वेला संस्कृत जगतः समक्षम् आगता वर्तते। स कालः गतः। एकं संस्कृत श्लोकं स्वीकृत्य अस्माकं यः सत्कारः भवति स्म सः कालः अधुना गतः। अवलोकितवान् अस्मि। एकेन पण्डितेन एकः श्लोकः कथितः चेत् नमस्कारं कर्तुं पङ्क्तिः भवति। अरे क्या बात है, विद्या ददाति विनयं, किं वदति विनयाद् याति पात्रत्वात्। वाह वाह। अधुना एनं श्लोकं वदतु, अन्यः बहून् प्रश्नान् कुरु। भवान् जानाति विद्या विनयं कथं ददाति? यतोहि विद्यया यदि विनयः प्राप्यते चेत् कियन्तः विनयशीलाः सन्ति इति वदन्तु संस्कृते एव। आचार्यः भारद्वाजमहोदयः आसन्, मध्ये सुरेन्द्रशर्माणः आसन्। एकं क्रिटिकल् थिङ्किङ्ग् इति मम आशयः आगतः, अहं तं बिन्दुं स्वीकृत्य वदामि। क्रिटिकल् थिङ्किङ्ग् इत्युक्ते किं? क्रिटिकल किं भवति? यदि रूढ़िगतः अर्थः स्वीकरणीयः है, क्या बोलते हो यार, क्या क्या संस्कृत, ये क्रिटिक है ना। हम तो यही समझते हैं, वयं तो एतद् गच्छामः, वयं क्रिटिक समालोचकाः न। क्रिटिकल थिंकिंग एतद् न भवति। उदाहरणम् एकं वदामि, अद्यतनीयम् उदाहरणं। प्रथमा या पङ्क्तिः आसीत् सभागारे, सा एकस्यापि सत्कारं न दृष्टवती। तान् त्यजन्तु, अरे ते स्वीकुर्वन्ति खलु। एकस्य 10 जनाः आगताः, इधर से भी लेना, इधर से भी लेना, कहीं छूट ना जाए। अनन्तरं किं जातं? तर्हि प्रश्नः कः? अहं समालोचनाया सा पक्षः मम सकाशे नास्ति, कदाचित् अहमपि तदेव कुर्यां, किञ्चित् अहं वृद्धः जातः अस्मि। परन्तु सम्मानिताः सभायाः कथम् असम्मानं कृतवन्तः इति पश्यन्तु। सम्मानिताः जनाः कथं सभायाः असम्मानं कृतवन्तः इति पश्यन्तु। वारं स्वीकृत्य यह कोपी मिलती, गुरुजी आशीर्वाद, आशीर्वाद तो ऊपर मिल गया, नीचे कौन सा लेना। केवलम एकं कथन वयं वदामः, संस्कृतात् जनाः शिक्षणं प्राप्स्यन्ति। दृष्टिं समाजस्य कृते कः दास्यति? संस्कृतज्ञः। सत्यमस्ति, संस्कृतज्ञः एव वदेत अभिवादनशीलस्य नित्यं वृद्धोपसेविनः। अन्य कः वदति नित्यं वृद्धोपसेविनः? 4 तस्य वर्धन्ते आयुर्विद्या यशोबलम्। तर्हि वस्तुतः परिवेशः परिवर्तमानः वर्तते, परन्तु किं तेन परिवर्तनेन अस्माकं वृत्तौ, अस्माकं व्यवहारे अपि परिवर्तनम् आगमिष्यति न वा इति अस्माभिः अधुना चिन्तनीयम्। प्रश्नः कः? आधुनिक परिवेशे संस्कृतम् अभिप्रायः कः? प्रथमं स्वीकरणीयः। आधुनिक परिवेशे संस्कृतेन किं स्यात् अथवा संस्कृतं कीदृशं स्यात्? कैसी संस्कृत होनी चाहिए अथवा संस्कृत के द्वारा क्या होना चाहिए? प्रश्न तो हो, ओपन एंडिंग प्रश्नः वर्तते, विषयः वर्तते। आधुनिक परिवेशे संस्कृतं, परन्तु क्रिया का, भावः कः? किं कुर्यात् अथवा संस्कृतं कीदृशं स्यात् अथवा उभयम्। अन्येपि आयामः भवितुम् अर्हन्ति यत्र मम दृष्टिः न गता, येषां तत्र अनुभवः स्यात् वक्तुं शक्नुवन्ति। तर्हि कीदृशं संस्कृतं स्यात् एवं संस्कृतेन किं करणीयम् इत्यत्रैव मन्ये यदि अस्माकम् आवर्षं चिन्ता भवति चेत् तर्हि काचन दृष्टिः भवति। अस्तु, एतयोः द्वयोः प्रश्नयोः उत्तरम् अस्माभिः एकवर्षे स्वीकरणीयं। तदर्थं का सभा, सभायाः प्रश्नः कः, विषयः कः, प्रशिक्षणं किं, प्रशिक्षणे केषां प्रशिक्षणं, प्रशिक्षणे पाठ्यक्रमः कः इति सर्वम् अस्माभिः चेतुं शक्यते, निर्धारयितुं शक्यते। केवलं संस्कृतमात्र विषयं स्वीकृत्य वयं कुत्रापि न प्राप्स्यामः।
वस्तुतः आचार्याणां किञ्चित् वचांसि श्रुत्वा ममापि किञ्चित् चिन्तनम् अभवत्। वस्तुतः सद्यः आधुनिकपरिवेशे संस्कृतं किं कुर्यात् इति बह्वीः समस्या। परिवेशः यथा झटिति परिवर्तनं याति तथा अस्माकं भाषायाः यत् स्वरूपं वर्तते तत्र तादृशं परिवर्तनं न याति। अहम् एकं प्रथमं बिन्दुम् उपस्थापयामि आधुनिकपरिवेशस्य आवश्यकता का अस्ति इति। वस्तुतः मम मनसि ध्याने न आगतं, रघुवीरेण उक्तम् अपि आसीत्, आचार्याः अपि उक्तवन्तः, परन्तु एतादृशाः जनाः अत्र वर्तन्ते, अतः अस्माकं परिसरे कामपि परियोजनां स्वीकृत्य केचन संस्कृतस्य विद्वांसः युवविद्वांसः आगताः सन्ति। तर्हि तेषां कार्यं किं, परियोजना का, आधुनिकपरिवेशे संस्कृतस्य तत्र स्थानं कथं कल्पनीयम्। एकम् उदाहरणं केवलं वदिष्यामि। एप्स् मध्ये यदि अमेजन् मध्ये वा अन्यत्र वा किं भोजनमेव स्वीकरणीयं चेत् यदि संस्कृतभाषया तत् एप् निर्मामः तर्हि किं किम् अपेक्षितं वर्तते। तर्हि सः ज्ञातवान् या शब्दावली अपेक्षिता अस्ति सा शब्दावली प्रायेण नास्ति एव, अतः निर्मेया। संस्कृते शब्दनिर्माणं सगर्भम् उच्यते लक्षशः कोटिशः। शब्दनिर्माणं कठिनं नास्ति, तस्य या अभिप्रेतः अर्थः वर्तते सः मानसम् अन्तःस्थलं स्पृशति न वा सः मुख्यः वर्तते। गृहीतुं समाजे कथं शक्यते। आङ्ग्ले किमर्थं वयं बहून् शब्दान् स्वीकुर्मः, कदाचित् लाघवमपि भवति, कदाचित् सारल्यमपि भवति, क्वचित् सरसता भी भवति। अतः सर्वे अधुना क्या टाइम हो गया, हिन्द्यां स्यात् संस्कृते स्यात् कुत्रचित् स्यात्, टाइम इति शब्दः शब्दे एव। अतः वस्तुतः संस्कृते कर्तुं बहु वर्तते। अहं केवलं बिन्दुद्वयं स्वीकृत्य अनन्तरं कदाचित् अवसरः लभ्यते वयं स्वीकरिष्यामः। वस्तुतः शिक्षायाः अभिप्रायः का। शिक्षाशास्त्री जनाः 50 उद्देश्यानि वदिष्यन्ति। नौकरी हो जाए, सामाजिक भी है, राजनैतिक भी है। एकस्यां कक्षायां कियन्ति उद्देश्यानि पूरयितुं शक्यन्ते, अथवा संस्कृतशिक्षकेन तानि पूरयितुं शक्यन्ते वा, संस्कृतशिक्षकः समर्थः, पाठ्यक्रमः तदनुगुणमस्ति न वा, एतत् सर्वम् अस्माभिः अवलोकनीयम् अवस्था। अतः वस्तुतः शिक्षायाः अर्थः कः वर्तते। लोग कहते हैं आत्मसाक्षात्कार। आत्मसाक्षात्कार तक नहीं जाऊंगा, परंतु आत्मपरिचयः तु स्यात्। अहं संस्कृतशिक्षकः, तस्य अर्थः कः। प्रथमः अर्थः, अहम् आङ्ग्लशिक्षकः। आङ्ग्लेन वदेत् खलु, भवन्तः स्वीकृष्यन्ति आङ्ग्लशिक्षकः आङ्ग्लेन न वदेत् चेत् सः आगत्य वदेत् अहम् आङ्ग्लशिक्षकः, भवन्तः न स्वीकृष्यन्ति, बालमपि पाठयितुं न प्रेषयिष्यन्ति। परंतु अहम संस्कृत शिक्षक, ये भी मुझे हिंदी में कहना हो तो ये बदलना पड़ेगा। इस परिवेश में हम जिंदा नहीं रह पाएंगे। जितना गौरव दिख रहा है उतना ही अंदर में कितना ह्रास होता चला जा रहा है वो हम नहीं देख पा रहे हैं। यूनेस्को अभी वदति सांस्कृतिकः विकासः बालस्यैव प्रमुखः प्रथमः, अन्यः कोऽपि विकासः सांस्कृतिक विकासः एव नास्ति चेत् तर्हि समाजे किं करिष्यति, राष्ट्रे किं करिष्यति। यत् किमपि शिक्षितम् अस्ति तत्र क्रिया मंडिता क्रिया एव नास्ति चेत्, आइए बैठिए यही नहीं बोल सकता हो, नमस्कार करने की संस्कृति न किमपि न स्यात्, एतदेव अभीष्टं प्रथमं खलु। तर्हि सम्प्रेषणमेव नष्टं वर्तते। वयं न जानीमः श्रेष्ठिनः ज्ञानवृद्धस्य एवं बहवः वयं समाजे अवलोक्यन्तः। पश्यन्तु, केवलम् इंटेलेक्चुअल इंटेलिजेंस अधुना नास्ति, एषः युगः मल्टिपल इंटेलिजेंस अस्ति।
वयम् आध्यात्मिकं कोलाहलं कुर्मः, स्पिरिचुवल इंटेलिजेंस अधुना आगतं वर्तते। यदि एतत् नास्ति चेत् यत् किमपि शिक्ष्यते तस्य अभिप्रायः, वयं एतत् किमपि निर्माणं करणीयं चेत् निर्माणं कृतवन्तः, परन्तु निर्माणस्य सदुपयोगः दुरुपयोगः वा? सदुपयोगः शिक्षा, दुरुपयोगः अशिक्षा इति स्पष्टं वर्तते। निर्माणे कृते अपि यदि समाजः सदुपयोगं कर्तुं न शक्नोति चेत् पश्यतु, शिक्षा नास्ति। तर्हि संस्कृतस्य यद् दायित्वं वर्तते, किमर्थं दायित्वम् अस्ति? यतोहि संस्कृतभाषायां साहित्ये च तानि स्रोतांसि वर्तन्ते, यानि स्रोतांसि पाठ्यचर्या दृष्ट्या अभीष्टानि वर्तन्ते। यदि पर्यावरणं पाठनीयं नैन्निपि वदति चेत् तर्हि भारतीयः संदर्भः स्यात्, संदर्भस्तु स्यात्, अस्तु नाम। काश्मीर में पहाड़ कैसे होते हैं, नदियाँ कैसे निकलती हैं, परंतु पाठ्यक्रम निर्माणे एतदेव आवश्यकं खलु वा? अथवा श्रुतांसि स्युः अस्माकं पुराणेषु किं कथितं वर्तते, इतिहासः पुराणेभ्यः वेदेभ्यः, परन्तु वयं कियत् पठामः, कियत् जानीमः। यदा वयं पाठ्यक्रमं रचयितुं गच्छामः, यदि वयं पर्यावरण संरक्षणस्य पाठं कुर्मः, अहं हिंदी में बोलूं, मैं शर्त लगाता हूँ पर्यावरण विषये एकमपि अक्षरं न पठितं स्यात् यदा अहं संस्कृतजनः पाठ्यक्रम निर्माण। तर्हि प्रथम अयं परिवेशः। यदि अस्माभिः पाठ्यक्रमः नो चेत् कुतः आगच्छति? मया अवलोकितं वर्तते शिक्षाशास्त्रे, वयमेव स्थापितवन्तः इकोलॉजी, प्रास्थिकं तंत्रम। आज तक मुझे समझ में नहीं आया ये है क्या। एवरीथिंग सर इज इंटेलेक्चुअल डिस्कोर्स। गपशप लगाएं और यहीं झाड़ें, गुरुवे निवेदितं गुराय निवेदितं और चल पड़े। तस्य किमपि योगः नास्ति। वेस्टर्न फिलॉसफी वयं किमर्थं तस्य क्रिटिसिज्म कुर्मः? केवलम इंटेलेक्चुअल डिस्कोर्स, ये कुछ नहीं, वो कुछ नहीं, वो कुछ नहीं। तर्हि अस्माकं परंपराः वदन्ति यदि एतत् असत्यम् अस्ति, तत् सत्यम् अस्ति चेत् इतः तत्र कथं गन्तव्यं? भक्त्या गच्छन्तु, साधनया गच्छन्तु, योगेन गच्छन्तु, किञ्चिदपि माध्यमेन गच्छन्तु इति वदति अपि। अतः निश्चितरूपेण यदा अस्माभिः पाठ्यक्रमः निर्मेयः, अस्माभिः अन्ये विषयाः अपि अधुना पठनीयाः भविष्यन्ति। अंतिमम, हम तो सब चाहते हैं कि सारे ही विषय हमको मिल जाएं और सारी पोस्टें हमको हो जाएं। नहीं चाहते हम लोग। सामाजिक विज्ञान भी संस्कृत से पढ़ाना शुरू हो जाए तो ये भी हमारी, विज्ञान भी कल को हमारे को मिल जाए तो ये भी हमारा। परंतु ये तो भवितुम् अर्हति वा? संस्कृत भाषा पाठनस्य भाषा, विज्ञानं संस्कृत माध्यमेन पाठनस्य भाषा भिन्ना भविष्यति न वा? तो हमें अन्यैः विषयशिक्षकैः सह मिलित्वा पाठनीयं स्यात्। विज्ञानशिक्षकाः अपि तत्र स्यात्। नो च शब्दाः कुतः आगमिष्यन्ति, परन्तु शब्दाः एव समर्थाः न भवन्ति, प्रेषणीयता। तथा टीम टीचिंग, कोऑपरेटिव टीचिंग इति आचार्यैः बहुविधम् उक्तमस्ति। अन्ते ऐक्यस् इति किं भवति इति आचार्यैः पृष्टं भवति। यही उक्तमस्ति, तेऽपि न जानन्ति। भारत की ज्ञान प्रणाली, भारत की ये ई है ना, जो सिर्फ बहुशः एतस्य निर्वचनं जायमानं वर्तते। रिलेटेड टू इंडिया, नो, नॉलेज रिलेटेड टू इंडिया नास्ति। रिलेटेड टू इंडिया क्या होता है? इंडिया तो जो ही है, उत्तरम या समुद्रस्य आद्रे चैव दक्षिणम पिता तथा इतना हिंदुस्तान। ऐक्यस इंडियन नॉलेज, अन्यत्र किमपि सिस्टम अस्ति, नॉलेज नास्ति। द सिस्टम टू डिसेमिनेट इंडियन नॉलेज, इट इज मेन क्या है? नॉलेज है, सिस्टम है। सिस्टम पीछे रह गया, ट्रेडिशन पीछे रह गई। भारतीय ज्ञाने एव सर्वे सन्ति तत्पठितम् अस्ति अस्माभिः। बताओ यार, वेदांत में क्या लिखना? अब भी ब्रह्म के बारे में लिख के देता। ब्रह्म विषये न लेखनीयम्। ब्रह्म कथम अन्यस्य मनसि स्थापयितुं हृदयंगमी कर्तुं शक्यते चेत् या प्रणाली सा प्रणाली यावत् अस्माभिः नाश्रीयते, अतः तद् विषये पठनीयम्। आप भवद्भिः कदापि चिन्तितम् एतत्? IKS इति NEP मध्ये लिखितं
IKS इत्यस्य भारः कुत्र दत्तः वर्तते? AICTE। सोचो, हमारी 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 विमान शास्त्र हमारा फलाना, हम आज भी कह रहे थे लोग 29 पांडुलिपियां मिल गई विमान शास्त्र लिखने की। अब तो बन जाना चाहिए विमान, तो कल ही बन जाना चाहिए विमान। ये क्या आत्ममुग्धता कीयते, कीदृशी एषा आत्ममुग्धता वर्तते? वस्तुतः अस्माकं तावदेव लक्ष्यं स्यात्। एते विचाराः वर्तन्ते, ये एतं विषयं जानन्ति ते आगच्छन्तु, तान् वयं शिक्षयामः। इतः अपि भवन्तः किञ्चित् निर्मातुं शक्नुवन्ति चेत् निर्माणं। ते जानन्ति, जर्मन् मध्ये, ऐर्लेण्ड् मध्ये ICCR वर्तते, भवन्तः जानन्ति, इण्डियन् कौन्सिल् आफ् कल्चरल रिसर्च। सौभाग्येन अहमपि वर्षत्रयं तत्र वर्ल्ड संस्कृत अवार्ड इत्यस्य सदस्यः आसम्। किमर्थं वदामि, तद् गौरवं वक्तुं न, परन्तु वैदेशिकजनानां शोधलेखा मया अवलोकिता महोदय। कथं तेषां दृष्टिः अस्ति। कालिदासे अधुना कः शोधः करणीयः, अस्माकं दृष्टिः एव नास्ति। तत्र पठामि चेत् कीदृशी दृष्टिः। क्रोशियातः अपि अस्मि। वर्षत्रयं यावत् केचन ऐर्लेण्ड् मध्ये कश्चन आसीत्, सः वेद विज्ञान गुरुकुलम् आगत्य पठित्वा गतवान्। वयं तु जयपुरमपि त्यक्तुम् इच्छामः, और कार्यभारः लभ्यते चेत् तदपि जयपुरे लभ्यते इति। तर्हि IKS किञ्चित् परिवेशः परिवर्तितः वर्तते। वयं किञ्चित् अखिलभारतीयाः भवामः, अन्येभ्यः अपि स्वीकुर्मः, मिलित्वा कार्यं कुर्मः। संस्कृतं नूनं प्रगतिं करिष्यति। संस्कृतभारतीं बाल्यात् अवलोक्य, अतः बहु कृतं वर्तते। एतत् कार्यमपि संस्कृतभारती स्वीकरोति चेत् अवश्यमेव करिष्यति। परन्तु एते विचाराः अवश्यमेव आवर्षं यदि चिन्तयामः, वयमपि आगच्छामः, कदाचित् वयं सम्भूय कर्तुं शक्नुमः। मनसि यदागतं केचन विचाराः मया प्रकटितः उक्त्वा विरमामि। धन्यवादः।